श्रीविष्णुसहस्रनां स्तोत्रं विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभु भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमागतिः अभ्ययः पुरुषः साक्षी क्षेत्रज्ञोक्षर एव च योगो योगविदाम् प्रधानः पुरुषेश्वरः नारशिंगावपुः श्रीमान् केशवः पुरुषोत्तमः शर्वः सर्वशिवस्ताणुर्भूतादिर्निधिरव्ययः शम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिदनोधाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टा इष्टविष्टस्तविरोध्रुवा अग्राह्य शाश्वतो कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतस्त्रीकुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो दुराधर्शः कृतज्ञः कृत्तिरात्मवान् सुरे सर्णं शर्म विश्वरेता प्रजा भव अहस्संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः सिद्धः सिद्धि शर्वादिरच्युतः दृशा कपिरमेयात्मा वसुर्वसुमनः सत्यः शमात्मा शम्मितः समः अमोघापुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरापप्रुर्विश्वयोनिशुचिस्रवाः अमृतः शाश्वतस्ताणुर्वरारोहो महातपाः सर्वगः सर्वगह जनार्दनः वेदो विद्विद्भ्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षशुराध्यक्षो कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्द्रष्टश्चतुर्भुजः भ्राजिष्णु भोजनं भोक्ता सहिष्णु सहिष्णुजगदादिजः अनगोऽपिजतो जेता विश्वयोनिर्पुनर्वशुः उपेन्द्रो वामनः प्रांशुरमोगा सुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्या सदा योगी वीरहामाधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्या वपुः श्रीमान् मेयात्मा महदाद्रिका महेश्वासो महीभरता श्रीनिवासशताङ्गतिः अनिरुद्धाशुरानन्दो गोविन्दो गोविदाम्पतिः मरिचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः श्रुतपा पद्मनाभः प्रजापतिः अमृत्योः सर्वदिक्सिंह सङ्घाता सन्धिमान् स्थिरः अजो दुर्मर्षणः सास्ता विस्तुतात्मासुरारिः गुरुर्गुरुतमो धामः शत्यशत्यपराक्रमः निमिषो निमिषस्रग्वि वाचस्पतिरुदारदि अग्रिणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवर्तात्मा संवृतः सम्प्रमर्दनः अहं संवत्सको बहिनिरनीलोधरणिधरः सुप्रसादः प्रसन्नात्मा विश्वदिग्विश्वविग्विभु सद्कर्ता सत्कृतः साधुर् जह्नुन्नारायणो नरः असङ्ख्येयो प्रमीयात्मा विशिष्टा शिष्टकृचुचिः सिद्धार्थ सिद्धसङ्कल्पः सिद्धिदासिद्धिसादनः वृषाहि वृषभो विष्णुर्वृषपरवा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशन अजस्तेजो धृतिर्धरः प्रकाशात्मा प्रतापनः दृधस्पष्टाक्षरो मन्त्रश्चन्द्राशुभ्रास्करद्युतिः अमृतांसुद्भवो भानु ससविन्दुसुरेश्वरः औषधं जगत् सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथ पवनपावनो नलः कामः कामकृत्कान्तः काम कामप्रदा प्रभुः युगादिकृद्युगाद्वर्तो नेकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजि अनन्तजेत् इष्टो विशिष्टशिष्टेष्ट शिखिण्डीनहुशोभृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुमहीधरः अच्युत प्रथितः प्राण प्राणदो वशवानुजः अपानिधिरधिष्ठानप्रमत्तः प्रतिष्ठितः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर्रादिदेवः पुरन्धरः अशोकस्तारणास्तारः शूरा सौरिर्जनेश्वरः अनुकूला सतावर्तः पद्मीपद्मनिभेक्षणः पद्मनाभोऽरविन्दाक्षः पद्मगर्भः शरीरभृत् महाधिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः सर्वभो भीमः शमयज्ञो हविर्हरिः लक्षन लक्ष्मीवान् लक्ष्मीमांसमितञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान्मिताशनः उद्भवः शोभणो देवः श्रीगर्भः करणं कारणं कर्ता विकर्ता गहनूगुह व्यैशायो व्यवस्थानः स्थानदो ध्रुवः परार्धि परमस्पृष्टः तुष्टः पुष्टः शुभेक्षणः रामोभिरामोभिरजो मार्गनेयोऽन्ययोऽन्ययः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठापुरुषा प्राणः प्राणदप्रणवस्पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतुः सुदर्शनः कालः परमेष्टिपरिग्रह उग्रहसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारहस्तावरस्ताणु प्रमाणः बीजमव्ययम् अर्थोऽनर्थो महाक्रोशो महाभोगो महाधनः अनिर्विष्णहस्तविष्टो भूधर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमः क्षामा समीहनः यज्ञायिज्ञो महिज्ञश्च क्रतुः शत्रः शतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुब्रदा सुमुखा सूक्ष्मा शुघोष सुखदा सुहृत् मनोहरो जितक्रोधो वीरो बाहुर्विदारणः स्वपनः श्ववशुव्यापि नैकात्मानेकर्मकृ वत्सरो वत्सलो वत्सि रत्नकर्मो धनीश्वरः धर्मगुब्धर्मकृद्धर्मी शतशत् चक्षरमक्षरम् अविज्ञातासहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमि संवस्त शिङ्गो भूतः आदिदेवो महादेवो देवेशो देवोभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगभ्यः पुरातनः शरीराभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपौम्रतमः सोमः पुरुजितः पुरुषोत्तमः विनयो जयः सत्यशङ्गो दशार्हासत्त्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अभोनिधिरन्तात्मा महोदधिसंयोतकः अजो महारः स्वभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनोनन्दः सत्यधर्मातिविक्रमः महर्षिकपिलाचार्यः कृतज्ञो मेदनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गाकृताकृतः महावराहो गोविन्दः सुषेणः कनकागदि गुह्यो गम्भीरोगहनो गुप्तचक्रस्गदाधरः वेद्याश्वाङ्गोचितः कृष्णो दृढः शङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहा नन्दी वनमाली हलायुध आदित्यो ज्योतिरादित्यः सहिष्णुगतिसत्तमः द्रविणप्रदः दिवस्पृशा सर्वदृग्याशो वाचस्पतिरयूनिजः त्रिशामा श्यामगः श्याम निर्वाणम् भिखजम्भिषक् संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणं शुभाङ्गशान्तिदस्त्रष्टा कुमुदः कुबलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषक्प्रियः अनिर्वर्ते निवर्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीदा श्रीशा श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमालोकत्रयाश्रयः स्वक्षा श्वङ्गशतानन्दो नन्दिज्योतिर्गणेश्वरः विजेतात्मा विधेयात्मा शतकीर्ति शतिकीर्तिछिन्नसंशयः उदीर्णः सर्वचक्षुर्नीशाश्वतस्थिरः भूषयो भूषणो भूतर्विशोकाशोकनासनः अचिस्मानच्चितं कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरीशूरजनीश्वरः त्रिलोकात्मा त्रिलोकेशः केशव केशिहा हरिः कामदेवा कामपाला कामी कान्ताकृतागमः अनिर्देश्यवपुरविष्णुर्वीरनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजामहोरगः महाकर्तुर्महायज्वा महायज्ञो महाहविः स्तभ्यस्तव प्रियः स्तोत्रं स्तुतिस्तोमारणप्रियः पुण्यकीर्तिरनामयः पुण्यपुण्यकीर्तिरनामयः मनोवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कृतिसत्ता सद्भूतिसत्परायणः सूरसेनो यतुश्रेष्ठः सन्निवासुयामुनः भूतवासो वासुदेव वासुदेवः सर्वासुनिलयो नलः दर्पः दर्पतो तृप्तो दुर्धरोथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शान्तमूर्तिशताननः एको नैकस्तवः कं किं यदत्तः पदमुनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनागदि वीरहाविषमः शून्यो धृतासीरचलश्चलः अमानीमानदोमान्यो लोकस्वामीतलोकधृग् सुमेधामेधजोधन्यः सत्यमेधाधराधरः तेजोवृषो धृतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नेकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुर्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदे कपात् समावर्तो निवृत्तात्मा दुर्जेयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकशाङ्गः सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दरत्ननाभाशुलोचनः अर्को वाचसनः शृङ्गी जयन्त सर्वविजयी सुवर्णविन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो नीलः सर्वज्ञः सर्वतोमुखः सुलभ सुभ्रतः सिद्धः शत्रुजिच्छत्रुतापनः नन्यग्रोधो दुम्बरो अस्वस्थश्चाणुरान्ध्रनिषूदनः सहस्रार्चि सप्तजिह्वा सप्तमेधा सप्तवाहनः अमूर्तेरनघोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृशः स्थूलो गुणभन्निर्गुणोर्महान् अनिर्धः स्वधृतः स्वस्य प्रागवंशो वंशवर्धनः भारभृत्कथितो योगी योगीश्व सर्वकामदः आश्रमाश्रमणः सामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसङ्गो नियन्ता नियमो यमः सत्त्वनः सत्विका सत्यः सत्यधर्मपरायणः अभिप्रायप्रियाहुर्ह प्रियकृत्प्रीतिवर्धनः विहाय सगति ज्योति ज्योतिः सुरुचिर्हुतविग्भु रविर्विरोचनः सूर्या सविता रविलोचनः अनन्तो हुत भुग्भोक्ता शुकदो नैकजोग्रजः अनिर्विष्णा सदा मर्षि लोकधिष्ठानमद्भुतः सनात्सनातनतमः कपिलः कपिरभ्ययः स्वस्तितः स्वस्थकृस्वस्ति स्वस्ति, स्वस्ति भुक्स्वस्ति दक्षिणः औरोद्रः कुण्डली चक्री विक्रम्योजितशासन शब्दातिङ्गशब्दशः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः शमिणावर विद्वत्तमो वितभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः श्रीजितर्मन्नुर्भयापः चतुरग्रो गम्भीरात्मा विदुषो व्यादिशो दिशः अनादिर्भुर्भवो सुवीरो रुचिराङ्गदः जननो जन् जन्माद्र भीमो भीमपराक्रमः आधारनिलयोधाता पुष्पहासा प्रजागरः ऊर्ध्वगासत्पथाचारः प्राणदः प्रणवः प्रणः प्रमाणं प्राणनिलयः प्राणः प्रत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्मृत्यो जरातिग भूर्भवः स्वस्तरुस्तारः सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृत् यज्ञे यज्ञभुगज्ञसाधनः यज्ञान्तः कृत् यज्ञगुह्य मनन्नाम मनाद् एव च आत्मयोनि स्वयं जातो वैखानः श्यामगायनः देवकीनन्दनस्तृष्टा क्षितीशापापनाशनः शङ्खभृन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वा प्रहरणायुधः वनमाली गदी शारङ्गी शङ्खी चक्री च नन्दकी श्रीमन्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु